वेदांत विद्वांसः रामकृष्ण कोटा ईश्वर शास्त्रिणः प्रार्थ्यन्ते शिवानंदलहरी इति विषयमवलम्ब्य स्वीयं पत्रं प्रस्थापयति। श्री गुरुभ्यो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। स्तुति पुराणानाम् आलयं कर्णालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। सभायै नमः, सभापतिभ्यश्च नमः। अत्र विद्यमान सर्वेषां विद्वांसानां सादरं नमस्कारं समर्प्य शिवानन्दलहरी इति तत्र शीर्षकं स्वीकृत्य जगद्गुरु श्री शंकर भगवत्पादाचार्याणां 500 आराधनोत्सवम् उद्दिश्य प्रचार्यमाणायाम् अस्यां सभायां भगवत्पादस्य स्तोत्रमन्वयं तत्र विशिष्य शिवानन्दलहरी इति शीर्षकं स्वीकृत्य वक्तव्यम् इति आदिष्टम्। अद्वैत वेदांत सिद्धान्तस्य प्रतिष्ठापकत्वेन प्रसिद्धैः शंकर भगवत्पादैः भाष्यैः प्रकरणग्रन्थैश्च साकं बहून् तत्तद् देवता स्तुति रूपान् स्तोत्रांश्च रचयामास। यथा गणेश पंचरत्नं, सुब्रह्मण्य उदयं, श्री दक्षिणामूर्ति अष्टकं, सौंदर्य लहरी, शिवानंदलहरी, अच्युताष्टकम् इत्यादि। एवं प्रकारेषु ग्रन्थेषु शिवानंदलहरी अन्यतमः। अधुना शिवानन्दलहरी स्वीकृत्य तत्र विद्यमाना कानिचित् विशेषणानि प्रदर्शयितुं यतते। यद्यपि भाष्यकारः अद्वैतमतस्थापकत्वेन प्रसिद्धः, तथापि परैः क्रियमाण अपोहः अस्ति यत् अद्वैतमते केवलं निर्गुणोपासनमेव प्रतिपाद्यते, कर्म अनुष्ठानस्य आवश्यकता नास्ति, देवता उपासना ईश्वर भक्तिश्च नास्ति इति। परन्तु स्वीय प्रस्थानत्रय भाष्ये बहुषु स्थलेषु तस्य संशय बीजस्य निमार्जनं कृतम्। यथा सूत्रभाष्ये स्वगुण ब्रह्म उपासना द्वारा निर्गुण ब्रह्मणः ज्ञानं प्राप्यते इति प्रदर्शितम्। अन्तराधिकरणे स्थानं व्यपदेशाच्च इति सूत्रस्य भाष्य अवसरे एतत् लिखितम्। निर्गुणमपि सद्ब्रह्म नामरूपगते गुणैः स्वगुण उपासनार्थं तत्र तत्र उपदिश्यते इति एतदपि युक्तमेव। सर्वगतस्यापि ब्रह्मणः उपलब्ध्यर्थं स्थानविशेषो न विरुध्यते, सालग्रामैव विष्णोः इति एतत् अपि युक्तमेव। अपि च तत्र एव स्यात् परमेश्वरस्यापि इच्छावशात् मायामयं रूपं साधक अनुग्रहार्थम् इति उक्तम्। अपि च भगवद्गीतायां मांशयो अव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्मभूयाय कल्पते इति श्लोकस्य भाष्य अवसरे भगवत्पादैः एवं प्रतिपादितं। भगवती निष्काम भक्ति करणमेव कर्मयोग निष्ठायाः परमरहस्यम् इति। मोक्ष साधन सामग्र्यां भक्तिरेव करीयसी इति सुप्रसिद्धमेव। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम् इति गीतावचनम्। भक्तिस्तु ज्ञानकर्म अपेक्षया सुलभतमश्च, तदेव मुख्यतया प्रतिपादयति भाष्यकारः अस्मिन् काव्ये ग्रन्थे। अधुना भक्ति विषयः किञ्चित् दृश्यते शिवानन्दलहर्यां। प्रथमतः भक्तिर्नाम का, तस्य निर्वचनम् अस्मिन् श्लोके प्रदर्शितम्। अंकोलं निजबीजसन्तत् अयस्कान्तोपलं सूचिका, साध्वी नैज विगुंलताक्षितिरुहं सिन्धुस्तरिद्वल्लभं, प्राप्नोति ह्ययथा तथा पशुपते पादारविन्दद्वयं, चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते इति। अंकोलबीज संततिः अंकोलमिव, सूचिका अयस्कान्त उपलवमिव, साध्वी वल्लभमिव,
लता तनुमिव नदी समुद्रमिव अत्र पशुपतिः आकर्षकः भक्तश्च आकृष्यमाणः। सर्वत्र अस्मिन् श्लोके पूर्वपूर्वापेक्षया उत्तरत्र भक्तेः उत्कर्षः प्रतिपादितः। अपि च अम्बरीष उपाख्याने अहं भक्तपराधीनो रस्वतन्त्र इव द्विज साधुभिर्ग्रस्तहृदयो भक्ते भक्तजनप्रियः इति भगवद्वचनम् अनुसृत्य आचार्यैः अत्र कण्णप्पनायनार् इति शिवभक्तस्य चरित्रमपि प्रदर्शितम्। मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते गण्डूशाम्बुनिशेषणं पुररिपोर्दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किं न करोत्यहो वनशरो भक्तावतंसायते इति। अत्र कण्णप्पनारायण विषये तावत् तत्र तस्य पादुकाः पशुपतेः कूर्चावत् तत्र स्थितम्। तस्य गण्डूषेण तस्य परमेश्वरस्य अभिषेकः कृतः। अपि च मांसः नैवेद्यरूपेण कृतः। परन्तु एतत् सर्वं दृष्ट्वा अपि तस्य मनसि विद्यमानभावः एव सर्वोत्कृष्टः इति तस्य सः एव तत्र भक्तिर्नामकः भक्तः कः इति तस्य उदाहरणरूपेण सः एव सर्वश्रेष्ठः इति अत्र दर्शितवान्। अधुना शिवानन्दलहर्यां किञ्चित् काव्यप्रतिभा दृश्यते। अधुना अस्मिन् काव्ये विद्यमानानि काव्यविशेषणानि कानिचित् दृश्यन्ते। आचार्यः स्वयमेव अस्य काव्यस्य माहात्म्यं प्रदर्शितम् अस्मिन् श्लोके। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषादिविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वां गृहाण। एतत् श्लोकस्य विषयं किम् चेत् वधूविषये काव्यविषये च अत्र वक्तुं शक्यते इति। अत्र रूपकालङ्कारो वा अत्र श्लेषालङ्कारो वा अत्र उभयमपि अत्र वक्तुं शक्यते। अत्र कविता कन्यकाम् इति अस्ति। तत्र कन्यायाः लक्षणं कदा भवितव्यम् इति सर्वालङ्कारयुक्तां तेषां कन्यायाः वचनं तावत् सरलपदयुतां भवितव्यं, साधुवृत्तां भवितव्यं, सद्भिः संस्तूयमानां भवितव्यं, सरसगुणयुतां भवितव्यं। कन्यायाः लक्षणं कथम् इति चेत् एतादृशकन्या एव इति द्रष्टव्यम् इति लक्षितां लक्षणाढ्याम् इति उक्तम्। उद्यद्भूषा विशेषाम् इति भूषणानि तेषां सन्ति इति उद्यद्भूषा विशेषम्। उपगतविनयां तेषां विनयं भवितव्यम् इति द्योतनादिर्थरेखां कल्याणीं हे गौरीप्रिय कल्याणीं देव मम कन्यां गृहाण इति एकम् अर्थम्। अथवा मम कवितां गृहाण। कीदृशं कविताम् इति सर्वालङ्कारयुक्ताम्। अस्मिन् काव्ये सर्वाणि अलङ्काराणि सन्ति। सरलपदयुक्तां सर्वेषां पदानामपि सरलरूपेण भवति। साधुवृत्तां सर्वाणि वृत्तानि अस्ति। सद्भिः संस्तूयमानम् अस्ति अयं काव्यं। सरसगुणयुक्तां लक्षितां काव्यं कथं भवितव्यम् इति तादृशलक्षणा सर्वत्र अत्र सम्यक् रूपेण भवति। उद्यद्भूषा विशेषां सर्वाणि भूषणानि अस्मिन् काव्ये अस्ति इति विनयेन कल्याणीं हे गौरीप्रिय मम काव्यां स्वीकुरु इति अन्यत् अर्थमपि अस्ति। अधुना काव्यविषये तावत् सर्वालङ्कारयुक्तम् इति उक्तं किल, तत्र दृश्यते रूपक विभव श्लेष हेतु आक्षेप इत्यादि बहूनि अलङ्काराणि अस्मिन् काव्ये विद्यन्ते इति स्वयमेव प्रतिपादितम्। उपमाकालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं मागे सन्ति त्रयो गुणाः इति सुप्रसिद्धं वाक्यं। परन्तु भगवत्पादे सन्ति त्रयो गुणाः इति वचनमपि अत्यन्तं उचितमेव। किमर्थमिति चेत् अस्मिन् ग्रन्थे अस्मिन् काव्ये मनसः तुलना 22 पदार्थेभ्यः कृतवन्तः। तद्यथा द्वितीयश्लोके बीकुल्या सरणिषु पतन्ति इति सरणित्वेन अत्र रूपकालङ्कारम्। नवमे एकादशे एकपञ्चाशते च चेतस्सरसिजं मदीयं हृत्पद्मं मनोराजीहे इति पद्मत्वेन कृतं। तत्र भ्रमालङ्कारः, प्रतिषेधालङ्कारः, अर्थापत्यालङ्कारश्च। 20तमे तावत् हृदय कपि मत्यन्तचपलम् इति कपित्वेन कृतं। तत्र रूपकालङ्कारः। 21तमे तावत् चेतस्फुटपथकुटी इति कुटीरत्वेन
कृतं रूपकालङ्कारः। द्वाविंशतितमे चेतश्चोरम् इति चोरत्वेन कृतं अत्र रूपकालङ्कारः। सप्तत्रिंशतितमे मनोमन्थानम् इति मन्थानत्वेन कृतं अत्रापि रूपकालङ्कारः। एकोनचत्वारिंशतितमे मानसपुण्डरीकनगरे इति नगरत्वेन कृतं तत्र भाविका अलङ्कारः। चत्वारिंशतितमे हृत्केदार इति केदारत्वेन कृतं तत्र हेत्वलङ्कारः। द्विचत्वारिंशतितमे मामकमनोदुर्गेः इति दुर्गत्वेन कृतं तत्र रूपकालङ्कारः हेत्वलङ्कारः। त्रिचत्वारिंशतितमे मनःकान्तार सीमान्तरे इति वनत्वेन कृतं तत्र रूपकालङ्कारः। चत्वारिंशतितमे चेतकुहरे इति गुहात्वेन कृतं तत्र विभवालङ्कारः। पञ्चचत्वारिंशतितमे चेतपक्षिणी पक्षि शिखामणे इति पक्षित्वेन कृतं तत्र विभवालङ्कारः। तत्र षट्चत्वारिंशतितमे अष्टाचत्वारिंशतितमे च मानसराजहंस इति मनोहंसावहंस इति हंसत्वेन कृतं तत्र विभवालङ्कारः। एकोनपञ्चाशीतितमे मानसाकायमानपटली इति पटलित्वेन कृतं तत्र हेत्वलङ्कारः। द्विपञ्चाशतितमे मनश्चातकः इति चातकपक्षित्वेन कृतं तत्र रूपकालङ्कारः। चतुष्षष्टितमे मच्चेतो मणिपादुका विहरणम् इति मणिपादुकत्वेन कृतं तत्र रूपकालङ्कारः। चतुस्सप्ततितमे चेतपेटी इति पेटिकात्वेन कृतं तत्र रूपकालङ्कारः। पञ्चसप्ततितमे चेतुस्तुरङ्गमधिरुह्य इति तुरङ्गत्वेन कृतं तत्र चेदालङ्कारः। षट्सप्ततितमे मनस्ताटकः इति तटाकत्वेन कृतं तत्र रूपकालङ्कारः। सप्तसप्ततितमे अष्टसप्ततितमे च वधूर्विरहणीयः इति वधूत्वेन कृतं तत्र उत्प्रेक्षलङ्कारः। चतुरशीतितमे बुद्धिकन्या इति कन्यात्वेन कृतं तत्र परिकरालङ्कारः। षण्णवतितमे सप्तनवतितमे च हृदयमदेवं मद इमं मनःकरी इति इबत्वेन कृतं तदपि हेत्वलङ्कारः। एवम् अत्र एकस्यैव मनसस्य तत्र द्वाविंशति पदार्थेभ्यः तत्र तुलना कृतम्। इतोपि श्लोकद्वये श्लेष अलङ्कारस्य प्रयोगः दृश्यते। यथा संध्यारम्भ विजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमर अभिरामसकृत् सत्वासना शोभितं भोगीन्द्रावरणं समस्त सुमन पूज्यं गुणाभिष्कृतं सेवे श्रीगिरि मल्लिकार्जुन महालिंगं शिवालिंगितम्। एतत् श्लोकं परमेश्वरविषये मल्लिकार्जुनविषये च पुष्पविशेषविषये च वक्तुं शक्यते। सन्ध्यारम्भविजृम्भितं नाम अत्र परमेश्वरविषये उच्यते अत्र सन्ध्यायां विजृम्भितं भवति नाट्यं करोति इति। अत्र शुचिशिरस् नाम अत्र उपनिषदैकगम्यः इति शुचिशिरः तत्र उच्यते। तत्र शुचिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराम इति तत्र भ्रमराम्बा साकं तस्य प्रेमा अस्ति इति सप्रेम भ्रमराम्बि नमस्कृते। सद्वासना शोभितं यस्य तावत् सद्वासना अस्ति तेषामेव सः शोभितं भवति इति। श्री भोगीन्द्र आभरणं नाम तस्य नागः तस्य आभरणरूपेण भोगीन्द्र नाम अत्र नागः नागेन्द्रः तस्य आभरणम् इति। समस्त सुमनः पूज्यं तत्र सुमनः पुष्पेण पूज्यं भवति गुणाभिष्कृतं। तादृश श्रीगिरि नाम अत्र श्रीशैलगिरि श्रीशैले विद्यमान मल्लिकार्जुनस्य नमस्करोमि सेवा करोमि इति एकम्। अन्यत्र तावत् पुष्पविशेष सन्ध्यारम्भविजृम्भितं सन्ध्यायामेव विजृम्भितं भवति एतादृशपुष्पं शुचिशिरस्थानान्तराधिष्ठितं तत्र तस्मिन् पर्वते एव तत्र अधिष्ठितं भवति एतादृशपुष्पं। सप्रेम भ्रमराभि तत्र अत्र भ्रमरा शब्देन भ्रमरः एव स्वीक्रियते न तावत् भ्रमराम्बा इति। तादृश भ्रमरः साकं सप्रेमेण भवति इति। सद्वासनायुक्तं भोगीन्द्राभरणं यस्य भोगे आसक्तिः अस्ति तस्य आभरणम् इदम् इति भोगीन्द्राभरणं। समस्तसुमनं सर्वे यत्र सुमनः अस्ति पुष्पेषु तेन पूज्यं भवति गुणाभिष्कृतम् इति। तादृशपुष्पं मल्लिकार्जुनं प्रति समर्पयामि इति। एकस्यैव श्लोकस्य श्लेष अलङ्काररूपेण अत्र उभयत्र तत्र अर्थः वक्तुं शक्यते। पुनः भृङ्गीचानट उत्कट करिमदग्राहि स्फुरन्माधवाह्लादो नादयितो महासितविपु पञ्चेषुना चारुधः तत्प्रक्षः सुमनोपनेषु स पुनः साक्षात् मदीये मनो राजीवे भ्रमरादि
श्रीशैलवासी विभुः। एतत् श्लोकमपि पुनः परमेश्वरविषये भ्रमरविषये च वक्तुं शक्यते। भृङ्गी चानट उत्कटः नाम भृङ्गी नाम तस्य तालः यथा अस्ति तालवत् तस्य नाट्यं परमेश्वरस्य नाट्यं भवति इति। करिमलग्राही इति तावत् अत्र गजाननस्य गजेन्द्रमोक्षविषये तत्र उक्तं। स्फुरन् माधव आह्लादो न माधवः विष्णुः तस्य आह्लादः तं दृष्ट्वा आह्लादः भवति इति मोहिनी अवतारविषये तत्र उक्तं। नारयितो महासितविभुः पञ्चेषुणाचारुधः इति कामेश्वरः तेन पूजितः इति। सत्पक्षः सुमनो वनेषु च पुनः साक्षात् मदीये मनो मम मनराजीवे भ्रमरादिपो विहरतां श्रीशैलवासी विभुः इति। पुनः तत् भ्रमणः तत्र भ्रमणविषये उच्यते भृङ्गी चानक उत्कटः नाम भृङ्गः भृङ्गी यदा वदति तद्वत् नाट्यं करोति इति भृङ्गी चानकोटः इति। करमलग्राही स्फुरन् माधवाह्लादौ इति तत्र पुनः तत्र माधवः नाम अत्र वसन्त ऋतुः इति। तादृश वसन्त ऋतौ तत्र भ्रमरस्य आह्लादः भवति इतिवत्। एवमपि अस्य श्लोकस्यापि अर्थः वक्तुं शक्यते इति। पुनः अत्र साधुवृत्तम् इति पूर्ववृत्तं साधुवृत्तम् इति प्रयोगः अस्ति। एवम् अत्र शिखरणी शार्दूलविक्रीडित वसन्तमालिका पुष्पिताग्रा धृतविलम्बित मालिनी वसन्ततिलका आर्या स्रग्धरा इत्यादि वृत्तानि प्रयुक्तानि सन्ति। एवं काव्येषु भगवत्पादस्य प्रतिपा दृश्यते। बाणोच्छिष्टं जगत्सर्वम् इति वाक्यमपि भगवत्पादोच्छिष्टं जगत्सर्वम् इत्येव भवितव्यम् इति अस्माकं गुरुचरणानाम् अभिप्रायः। अधुना पुराणविषये अस्मिन् काव्ये विद्यमान पुराणघट्टानि तत्र दृश्यते। पुराणे विद्यमान परमशिवस्य लीलाः बहुषु स्तरेषु प्रदर्शितं। तद्यथा 15 श्लोके ब्रह्मणः शिरश्छेदनं, 23तमे लिङ्गोद्भवं, चतुष्षष्टितमे मार्कण्डेयस्य आयुर्दानं, 31तमे कालकूटविषप्राशनं च। एवम् अन्ते गत्वा अत्र फलश्रुतिरूपेणापि एकः तत्र श्लोकः अस्ति। एवं भक्तिरसपूरितस्य अस्य काव्यस्य फलश्रुतिः इत्थं प्रदर्शितं भाष्यकारैः। आद्या विद्या हृद्गता निर्गतासीत्, विद्या हृद्या हृद्गता तत्प्रसादात्, सेवे नित्यं श्रीकरं त्वत्पदाब्जं, भावे मुक्ते भाजनं राजमौले इति। हे राजमौले, त्वत्प्रसादात् हृद्गता अनादिभूता अविद्या निर्गता अभूत्। या अविद्या हृदयग्रन्थिं नाशयति सा विद्या आविर्भूता। तस्मात् श्रीकरं मुक्तेर्भाजनं तव पादाब्जं नित्यं ध्यायामि इति यथाशक्ति उक्त्वा तत्र विरमामि।